कल्याणमन्दिरमुदारमवद्य भेदी भीताभयप्रदमनिन्दितमङ्क्रिपद्मं संसारसागरनिमज्जदशेष पोतायमानमपि न म्यजिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिमाम्बुराशे स्तोत्रं सुविस्तृतमतिर्न विभुर्विधातुं तीर्थेश्वरस्य कमठस्मयधूमकेतोस्याहमेष किल संस्तवनं करिष्ये सामान्यतोऽपि तव वर्णयितुं स्वरूपामस्मादृशः दृष्टोऽपि कौशिकशिशुर्यदिवादिवान्तो रूपं प्ररूपयति किं किल मोहक्षयादनुभवन्नपि नाथमार्त्यो नूनं गुणं गणयितुं न तव कल्पान्तवान्तपयसः प्रकटोऽपि येतकेन जलधिर्ननुरत्नराशि अभ्युद्यतोस्मितवनाथ जडाशयोऽपि कर्तुं स्तवं लशदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वदियाम्बुराशे ये योगिनामपि नयन्ति यन्ति गुणस्तवेष वक्तुं कथं भवति तेषु ममावकाशः जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिराननुपक्षिणोऽपि आस्तामचिन्त्यमहिमाजिनसंस्तवस्ते नामापिति भवतो भवतो जगन्ति तीव्रातपोपहतपन्थजनान्निदाघे प्रीणाति पद्मसरसः सरसो निलोपी हृद्वर्तिनी त्वयि विभो शिथिलीभवन्ति जन्तोक्षणेन निबिड अपि कर्मबन्धा सद्यो भुजङ्गममया इव मध्यभागमभ्यागते वनशिखण्डिनि चन्दनस्य मुच्यन्त एव मनुजः सहसाजिनिन्द्र रौद्रैरुपद्रवशतैस्त्वयि वीक्षितेऽपि गोस्वामिनी सुरित दष्टमात्रे चौरैरिवाशुपशवः प्रपलायमानैः त्वं तारकोचिनकथं भविनं त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः यद्वा तृतिस्तरति यज्जलमेष नून मन्तर्गतस्य मरुतः स किलानुभावः यस्मिन्हरप्रभुतयोऽपि हत प्रभावः सोऽपि त्वया रतिपतिः क्षपितः क्षणेन विद्या पयसाथयेन पीतं न किं तदपि स्वामिन्ननल्पगरिमाणमपि प्रपन्ना स्वां कथमहोरदये दधानः जन्मो दधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्त यदि वा प्रभाव क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदाबत कथं किल कर्मचौरा प्लोषत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि योगिनो जिनसदा परमात्मरूपमन्वेषयन्ति हृदयम्बुजकोशदेशे पूतस्य निर्मलरुचेर्यदि वा किमन्य दक्षस्य सम्भवि पदं ननु कर्णिकाय भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रा नलादुपलभावमपास्य चामीकरत्वमचिरादिवधातु चामीकरत्वमचिरादिवधातुभेदः अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्यैः कथं तदपि नाशयसे शरीरम् एतत्स्वरूपमथमद्य विवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावः आत्मा मनीशिबिरयं तदभेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावः पानीयमप्यमृतमित्यनुचिन्त्यमानं किं नाम मनो विषविकारमपाकरोति त्वामेव वीततमसंपरवादिनोऽपि नूनं विभो किं काच कामलिभिरीशसितोऽपि शङ्खो नो गृह्यते विविधवर्णविपार्ययेण धर्मोपदेशसमये सविधानुभावा जनो भवति ते तरुरप्यशोकः अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः चित्रं विबो कथमवङ्कविन्तमेव विश्वक्पतत्यविरलासुरपुष्पवृष्टिः त्वद्गोचरेषु मनसं यदि वा मुनीश गच्छन्ति नूनमद एव हि बन्धनानि स्थाने गभीरहृदयो दधिसम्भवायः पीयूषतं तव गिरः समुदीरयन्ति पित्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरामरत्वम् स्वामिन् सुदूरमवनम्यसमुत्पतन्तो मन्नी वदन्ति शुचयः सुरचामरोगः येस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतयः खलु शुद्धभावः श्यामङ्गभीरगिरमुज्ज्वल हेमरत्न सिंहासनस्तमिह

निरागतं व्रजति को न सचेतनोऽपि भो भो प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रति सार्थवाहम् एतन्निवेदयति देवजगत्त्रयाय मन्ये सुरदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विदुरयं विहताधिकारः मुक्ताकलापकलितोच्छ्वसितातपत्र व्याजात्रिधा द्रुततनुर्ध्रुवमभ्युपेतः स्वेन प्रपूरितजगत्त्रय कान्तिप्रतापयशशामिव सञ्चयेन माणिक्य हेमरजतः प्रविनिर्मितेन शालत्रयेण भगवन्नपितो विभाषी दिव्यस्रजोचिनमत्रिदशाीतिपानमुत्सृज्यरत्नरचितानपि मौलिबन्धन् पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमेषु मनसो एव त्वं नाथ जन्म जलदेर्विपराङ्मुख्रोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नं युक्तं हि पार्थिवनिपस्य सतस्तवैव विबो यदसि कर्मविपाकशून्यः विश्वेश्वरोऽपि जनपालकदुर्गतस्त्वं किं वाक्षरप्रकृतिरप्यलिपिस्त्वमीश अज्ञानवर्त्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतुः प्राग्भारसम्पृतनपंशिरजांसिरोषा दुस्थापि तानि कमठेन शठेन यानि छायापितैस्तवननाथः ताः ताशो ग्रस्तस्वमीभिरयमेव परं दुरात्मा यद्गर्जदुर्जितघनौघमदब्रबीमम् भ्रस्यत्तरिन्मुसलमन्सलघोरधारं दैत्येन मुक्तमथ दुस्तरवारिदग्रे तेनेव तस्य जिनदुस्तरवारिकृत्यम् ध्वस्तोर्ध्वकेशविकृता कृतिमार्त्यमुण्ड प्रालम्बभृद्भयदवक्त्रविनीर्यदग्निः प्रेतव्रजः प्रतिभवन्तमपीरितो यः सोऽस्या भवत्प्रतिभवं भव दुःखहेतुः धन्यास्त एव भुवनाधिपये त्रिसन्ध्यमाराधयन्ति विधिवत् विदुतन्यकृत्य भक्त्योल्लसत्पुलकपक्ष्मलदेहदेश पादद्वयं तव विभो भुवि जन्मभाजः अस्मिन्नपारभववारिनिधौ मुनीष मन्ये न मे श्रवणगोचरतान् आकर्णिते तु तव गोत्रपवित्रमन्त्रे किं वा विपत्विषधरी सविधं समेति जन्मन्तरेऽपि तव पादयुगं न देव मन्ये मया महितमीहि तदानदक्षं तेनेह जन्मनि मुनीषपराभवानं जातो निकेतनमहं मथिताशयानम् नूनं न मोहति निरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽषि मर्माविदो विदुरयन्ति हि मामनथः प्रोद्यप्रबन्धगतयः कथमन्यथैते आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतयिमयि सिमया विधृतोऽसि भक्त्या जातोऽस्मितिन च न बान्धवदुःखपात्रं यस्मात्क्रियाः प्रतिफलन्ति न भावशून्यः त्वं नाथ हे शरण्य कारुण्यपुण्यवसते वशिनां वरेण्यम् भक्त्या न ते मयि महे शदयां विधाया दुःखं कुरोद्दलन तत्परतां विधेहि निशङ्ख्यसारसरणं शरणं शरण्य मा साद्यसादितरिपुप्रथितावदातं त्वत्पादपङ्कजमपि प्रणिधानवन्द्यो द्योऽस्मि चिद्भुवनपावनहाहतोऽस्मि देवेन्द्रवन्द्यविदिताखिलवास्तु सार त्रायस्वदेव कुरुणारदपां पुनीः सीदन्तमद्य यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणं भक्तिः फलं किमपि सन्ततिसञ्चिताय तन्ने त्वदेकशरणस्य शरण्यभूयः स्वामी त्वमेव भुवनेत्रभवान्तरेऽपि इत्थं समाहि विधिवत् Cinindra, sandro lasak pula takancuki tangga bahagah. Taping banir malamukang bojabat talak siang. Ihsan stawang tawawi borat cayanti Jana na yan aku mada candra, prabas merasa raga sampat obuk tua. Ti ewi galitan malanica ya, aciranuk prabat diante.